बादेव फटुता कुले चतुरता गंभीर्यवक्षो हिता त्रैलभ्यं प्रभुता ग्रणे पुनता यस्य प्रसादात् भवेत् तं वन्दे शिवरूपिणं निजगुरु सर्वार्थसिद्धि प्रदम् चनाय करुण घना भरतम् तत्तस्य कल्याण गुणार्णवस्य वन्दे गुरुश्री शरणा दक्षिणे गणेशाय सिद्ध्या बुद्ध्या समेते गुणगणनिचयन् सर्वसङ्कष्टहरं यक्षैरक्षोभिः सम्प्रभुभिरालये दानवैरावै च सर्वागन्धेभिगम्याधिकमलमलम् भालचन्द्रं गजास्यम् रक्ताभं रत्नमालाधरभयकरम् श्रीगणेशं भजेऽहम् दक्षिणे गणेशाय अग्रे दुर्गाय नमः पृष्ठे भक्तबालाय नमः ऊर्ध्वे ब्रह्मणे नमः शिरसि महेश्वराय नमः